श्रीमात्रे नमः असौ नासावंशः तुहिनगिरिवंसध्वजपटी त्वदीयो नेदीयः फलतु फलम् अस्माकमुचितं वहत्यन्तर्म समृद्ध्यायत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया तव चन्द्रस्य पिबताम् चकोराणाम् आसीत् अतिरसतया चञ्चुजडिमा अतस्ते सीतां सोः अमृतलहरीम् पिबन्ति स्वच्छन्दं निशि निशिभृशं काञ्चिकधिया अविश्रान्तं पत्युः गुणगणकथाम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृषदच्छ सरस्वत्या मूर्तिः परिणमति माणिक्यवपुष रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डां स त्रिपुरहरनिर्माल्यविमुखै पिसाकेन्द्रोपेन्द्रैः शशिविशदकर् पुरसकलाः विलीयं ते मातः तव वदनताम्बूलकबलाः